वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वागर्थाविव सम्पृक्तौ जगतः पितरौ पार्वती परमेश्वरौ प्रणम्य अद्यतन वर्गस्य प्रारम्भं कुर्मः। प्रारंभे कालिदासस्य सूक्तिमेकां दृष्ट्वा अनन्तरम् अलङ्कारं प्रति गच्छामः। विषमप्यमृतं क्वचित् भवेत् अमृतं वा विषम् ईश्वरेच्छया। विषम् अपि अमृतं क्वचित् भवेत् अमृतं वा विषम ईश्वर इच्छया। विषम अमृतं भवति अथवा अमृतं विषम भवति, सर्वं ईश्वरस्य इच्छया एव। ईश्वरस्य संकल्पेन एव सर्वं सिद्ध्यति। यदि कष्टदायकं यदि चिन्तयामः ईश्वरेच्छया, ईश्वरस्य संकल्पेन सुखदायकं भवति। यत् सुखदायकं यदि चिन्तयामः ईश्वरेच्छया विपरीतमपि भवितुम् अर्हति। सर्वम् ईश्वर संकल्पः एव, ईश्वरस्य इच्छा एव। संप्रत्याः कार्यकर्तारः वयम् ईश्वरीयं कार्यं कुर्मः। संस्कृत कार्यं वयं कुर्मः। संस्कृत कार्यम् ईश्वरीयं कार्यम् अस्ति। स्वकार्ये निरतानां कृते सर्वथा अनुगृह्णाति ईश्वरः एव। अतः यद्यपि गृहात् बहिर्गन्तुम् अशक्ताः वयं, तथापि गृहे स्थित्वा ईश्वरीयं कार्यं कर्तुं समर्थाः भवामः। तदपि ईश्वरस्य इच्छा एव, ईश्वरस्य संकल्पः एव। अतः गृहात् बहिः गन्तुम् अशक्ताः इति दुःखं मा भवतु। ईश्वरः एकम् अवकाशं दत्तवान् अस्ति। गृहे स्थित्वा कार्यकरणार्थम् अवकाशं कल्पितवान्। तस्य सदुपयोगं कुर्मः। संस्कृतपठनं, संस्कृतपाठनं, संस्कृतकार्यकरणं सर्वं वयं कर्तुम् उद्युक्ताः। ईश्वरं प्रणम्य ईश्वर इच्छया सर्वं साधयामः। गतवर्गे वयं दृष्टवन्तः व्याकरणशास्त्रस्य विषयं स्वीकृत्य कालिदासः अलङ्काररूपेण प्रयोगं कृतवान् इति। अद्यापि तादृशम् उदाहरणं पश्यामः। शास्त्र सम्मतं यदस्ति अथवा शास्त्रे यत् प्रसिद्धम् अस्ति तादृशम् अंशं काव्ये सः आनयति। तद्वारा काव्यपठनेन अन्यशास्त्राणां परिशीलनमपि भवेत् इति कालिदासस्य मतिः। अतः एव सः काव्येषु स्वग्रन्थेषु अन्यशास्त्राणां विचारान् आनीतवान् अस्ति। अद्यतन विचारं पश्यामः। इदानीं विषयः एषः अस्ति। लवणासुरः अस्ति, तस्य वधनिमित्तं रामः शत्रुघ्नं प्रेषयति।
शत्रुघ्नस्य पृष्ठतः साहाय्यार्थं सेनामपि प्रेषयति रामः। शत्रुघ्नः स्वशक्ति प्रभावेन जयं प्राप्तवान् अस्ति, तस्य कार्यसिद्धिः भवति। तस्य सेना अलङ्काररूपेण अस्ति तावदेव। सेना कारणेन शत्रुघ्नः जयं प्राप्तवान्, तस्य कार्यस्य सिद्धिः अभवत् इति न। सेना पृष्ठतः अस्ति, नाम्ना अस्ति तावदेव। तस्य प्रयोजनं नासीत्, नाम तस्य सेनायाः उपयोगं न कृतवान्। स्वशक्तिप्रभावेन एव, प्रतापगुणेन एव सः जयं प्राप्तवान् इति वक्तुम् इच्छति कालिदासः। तस्मिन् सन्दर्भे व्याकरणशास्त्रं स्वीकृत्य उदाहरणं ददाति। अत्यन्त सरलः अंशः एव, सामान्यः अपि एतं व्याकरणांशं जानाति एव। अतः एव सः सरलरूपेण एकम् उदाहरणं व्याकरणांशं ददाति। श्लोकः एवमस्ति: रामादेशात् अनुगता सेना तस्यार्थसिद्धये पश्चात् अध्ययनार्थस्य धातोः अधिरिवाभवत्। राम आदेशात्, रामस्य आदेशात् सेना अनुगता, शत्रुघ्नस्य पृष्ठतः गच्छति इत्यर्थः। तस्य अर्थसिद्धये किं निमित्तं गच्छति शत्रुघ्नः? लवणासुरस्य वधार्थं गच्छति। तस्मिन् कार्ये तस्य सिद्धिः भवेत्। अतः साहाय्यार्थं रामः प्रेषयति उक्तवान्, अतः सेना गच्छति। सेना अनुगता, प्रथमम् अस्ति शत्रुघ्नः, पृष्ठतः अस्ति तस्य सेना। कार्यसिद्धिः कथम् अभवत्? सेना कारणेन वा? न, शत्रुघ्नस्य प्रभावकारणेन, शक्तिकारणेन अभवत्। अतः यद्यपि सेना अस्ति, तथापि सेनायाः उपयोगं विनापि जयं प्राप्तवान् शत्रुघ्नः। शत्रुघ्नस्य कार्यसिद्धिः अभवत्। एषः एव विचारः उक्तवान् अस्ति। एतन्निमित्तं यदा उदाहरणं ददाति तत्र कालिदासः वदति, धातुः इति अस्ति, अनन्तरं वयं जानीमः उपसर्गः इति एकः विषयः अस्ति व्याकरणशास्त्रे। उपसर्गाः क्रियायोगे, क्रियया सह यस्य योजनं कुर्मः तस्य नाम उपसर्गः। उपसर्गाः क्रियायोगे तस्य नाम उपसर्गः, तेषां नाम उपसर्गाः इति। उपसर्गाः क्रियायोगे। शिबिरेषु वयं प्रयोगं, साक्षात् प्रयोगं कुर्मः। यद्यपि धातुः उपसर्गः इति व्याकरणसंज्ञाम् अनुक्त्वा प्रयोगं कुर्मः। गच्छति आगच्छति, नयति आनयति, करोति स्वीकरोति, अनुकरोति, एवं बहुविध शब्दानां प्रयोगं कुर्मः। वाचयामः, वाक्यानि रचयामः। इदानीं धातुः अस्ति,
पूर्वम् अयं किं योजयामः? उपसर्गं योजयामः। धातोः पृष्ठतः, धातुः प्रथममस्ति, तस्य पृष्ठतः उपसर्गः अस्ति। इदानीं धातोः अर्थः उपसर्गकारणेन अथवा उपसर्गबलात् अर्थः भवति वा, धातोः बलात् अर्थः भवति वा इति चेत् उपसर्गः अस्ति, पृथक् अस्ति इति चिन्तयतु। इदानीम् उप, अनु, अ, अधि उपसर्गाः एते। धातुं विना, धातुना सह यदा न भवति तदा तेषाम् अर्थः, उपसर्गाणाम् अर्थः न भवत्येव, निरर्थकाः एव भवन्ति उपसर्गाः। धातुना सह यदा भवन्ति तदा एव अर्थं सूचयितुम्, अर्थं बोधयितुं समर्थाः भवन्ति। अतः अर्थबोधने धातोः एव प्राधान्यम् अस्ति। तदर्थम् एकम् उदाहरणं ददाति। अध्ययनार्थस्य धातोः, अध्ययनम् इति अर्थे अधीते इति वदामः। इ इति धातुः अधि इति उपसर्गपूर्वकं यदा भवति तदा अध्ययनम् इति अर्थः भवति। अध्ययनार्थस्य सूचनार्थं तन्निमित्तं धातोः, इ इति धातोः वस्तुतः इ इति चेत् गमनार्थं सूचयति, किन्तु तत्र किं करोति? अधिः, अधि इति उपसर्गं योजयति। धातोः अधिः इव, इदानीम् इ इति उपसर्गं विना अस्ति, गमनक्रियां बोधयति। इदानीं धातोः, इदानीं धातुः पूर्वमस्ति, पृष्ठतः किं पश्चात् अधि इति अस्ति, तदा किं भवति? अध्ययनम् इति अर्थः भवत्येव। केन कारणेन? केवलम् उपसर्गस्य कारणेन वा? न। इदानीं कालिदासः वदति, उपसर्गकारणं चेत् केवलम् अधि इति वदामः, अध्ययनम् इति भवति किल? न, उपसर्गस्य प्राधान्येन न, तत्र प्राधान्यम् इ इति धातुः एव। धातोः प्राधान्येन एव अस्य मुख्यत्वम् अस्ति, तेन कारणेन एव अध्ययनम् इति अर्थः आगच्छति। अतः धातुः एव प्रधानः अस्ति, धातुः एव अर्थं बोधयितुम्, अर्थसिद्धये, अर्थसिद्धिं कर्तुं समर्थः अस्ति। अतः अत्र धातुः अस्ति, उपसर्गः अस्ति। धातुः तस्य पृष्ठतः उपसर्गः अस्ति। उपसर्गस्य अर्थः पृथक् अर्थः नास्ति, निरर्थकः एव उपसर्गः, किन्तु सार्थकं कः करोति? धातुः एव करोति। एवमेव अर्थसिद्धये, अर्थसिद्धिनिमित्तं यम् अर्थं वयं वक्तुम् इच्छामः तस्य अर्थस्य निमित्तं धातुः एव अस्ति। धातुः एव अर्थं प्रतिबोधयितुं समर्थः अस्ति। अतः अत्र कालिदासः वदति, शत्रुघ्नस्य पृष्ठतः सेना अस्ति, सेनायाः पृथक् उपयोगः नास्ति, निरर्थकत्वमेव अस्ति सेनायाः, कारणं सः उपयोगमेव न कृतवान्। पराक्रमशाली अस्ति शत्रुघ्नः, अतः अर्थसिद्धये स्वकीय
जय निमित्तं सः सेनायाः उपयोगं न कृतवान्, केवलं सेना पृष्ठतः आसीत्। कारणं रामस्य आदेशः अस्ति, रामस्य आज्ञा अस्ति इति कारणेन सेना पृष्ठतः अस्ति, किन्तु सेनाम् उपयुज्य सः जयं न प्राप्तवान्, स्वशक्त्या प्राप्तवान्। अत्र सेना अनुगता सेना अस्ति, पृष्ठतः अस्ति सेना, सेना एव उपमेयम् अस्ति। कस्य पृष्ठतः अस्ति? शत्रुघ्नस्य पृष्ठतः अस्ति। शत्रुघ्नस्य कार्यसिद्धिनिमित्तं सेना अस्ति, किन्तु पृष्ठतः अस्ति। तः शत्रुघ्नः तस्य पृष्ठतः सेना, शत्रुघ्नः उपमेयं, तस्य पृष्ठतः सेना अस्ति, एतदेव उपमेयम्। उपमानं किं? धातुः, तस्य पृष्ठतः किमस्ति? उपसर्गः अस्ति। अतः अर्थसिद्धिनिमित्तं धातुः एव प्रधानः अस्ति। अत्र कार्यसिद्धिनिमित्तं शत्रुघ्नः एव प्रधानः अस्ति। नाम धातोः सामर्थ्येन एव अर्थसिद्धिः भवति। अत्र शत्रुघ्नस्य पराक्रमेण एव कार्यसिद्धिः भवति, कार्यसिद्धिः अभवत्। अतः उपमेयं यदा पश्यामः तत्र शत्रुघ्नस्य पृष्ठतः सेना अस्ति, शत्रुघ्नस्य जयः अभवत्, कार्यसिद्धिः अभवत्। उपमानं यदा पश्यामः धातुः अस्ति, धातोः पश्चात् पृष्ठतः उपसर्गः अस्ति। अत्र इ इति धातुः, उपसर्गः अस्ति अधि इति। अर्थबोधनार्थं समर्थः कः चेत् धातुः एव। अतः शत्रुघ्नस्य निमित्तं धातुः, सेनायाः निमित्तम् अस्ति उपसर्गः। अतः सेनायाः उपयोगं विना स्वसामर्थ्येन जयं प्राप्तवान् शत्रुघ्नः। शत्रुघ्नस्य कार्यसिद्धिः स्वबलेन अभवत् इति कथनसन्दर्भे धातुः पृष्ठतः यद्यपि उपसर्गः अस्ति, उपसर्गबलेन इति न, धातोः सामर्थ्यकारणेन एव अर्थसिद्धिः भवति इति। पश्चात् अध्ययनार्थस्य धातोः अधिः इव अभवत्। अधि इति उपसर्गः अस्ति, धातोः पश्चात् अस्ति, नाम पूर्वम् अस्ति। प्रथमं धातुः पृष्ठतः उपसर्गः अस्ति। इदानीम् अध्ययनम् इति धातुः, अधि इति उपसर्गः, अधीते अध्ययनम् इति अर्थः भवति। अध्ययनार्थसिद्धिः केन कारणेन? धातोः कारणेन। धातुः एव अर्थं बोधयितुं समर्थः अस्ति। अतः अत्र शत्रुघ्नः एव जयं प्राप्तुं समर्थः अस्ति। अतः स्वसामर्थ्येन जयं प्राप्तवान्। यथा धातुः स्वसामर्थ्येन अर्थं बोधयति, यद्यपि उपसर्गः अस्ति, किन्तु धातोः सामर्थ्येन अर्थबोधः भवति इति व्याकरणांशम्। उपसर्गसहितम्, उपसर्गपूर्वं यदा धातुः भवति कथम् इति वयं पठितवन्तः सामान्यव्यवहारे। तदेव अत्र तमेव अंशं स्वीकृत्य उक्तवान् अस्ति। उचितसन्दर्भे उचितम् उदाहरणं दत्वा शास्त्रपरिचयं कारितवान् अस्ति कालिदासः।
इतोपि एकम् उदाहरणं पश्यामः। अत्र शास्त्रे उक्तम् एकम् अंशं सः वदति, पंडितानां मध्ये शास्त्रज्ञानां मध्ये विषयः ज्ञातः अस्ति, तादृशम् एकम् उदाहरणं स्वीकृत्य काव्ये प्रयोगं करोति कालिदासः। अत्र सन्दर्भः, वर्णनसन्दर्भः एषः अस्ति। रामादीनां सन्ततिः, अग्रिमसन्ततिः, कुशलवादीनां परंपरा। इदानीं दशरथः, दशरथस्य पुत्राः रामादयः, एवं रामादीनां पुत्राः लवकुशाः, एवं परंपरा वंशः आगच्छति। वंशवृद्धिः अस्ति इति वक्तुम् इच्छति कालिदासः। वंशस्य वृद्धिः, समृद्धिः। दशरथः एकः एव, किन्तु तस्य पुत्राः चत्वारः, रामादयः चत्वारः। चतुर्णाम् अपत्यं, यदा अपत्यानि पश्यामः, 8 जनाः, 8 अपत्यानि। अतः वंशस्य वृद्धिः अस्ति इति। भिन्नः अष्टधा विप्रससार वंशः। वंशः विप्रससार, वृद्धिम् आप्नोति स्म। कथम्? अष्टधा भिन्नाः, 8 जनाः, 8 शाखाः इति। अष्टधा भिन्नः वंशः, एवं वंशः विप्रससार, वृद्धिम् अवाप, वृद्धिं प्राप्नोति स्म इति। कस्य वंशः? कीदृशः वंशः? चतुर्भुजांश प्रभवः वंशः। चतुर्भुजः नाम अत्र विष्णुः, नारायणः, तस्य अंशः एव अस्ति श्रीरामः। विष्णोः अवतारः एव किल, अतः रामः इत्यर्थः। चतुर्भुजांश प्रभवः, उत्पन्नः, उद्भवः, नाम रामात् उत्पन्नः। रामः, लक्ष्मणः, भरतः, शत्रुघ्नः सर्वे अपि ईश्वर अंशाः एव। तस्मात् उत्पन्नः वंशः अस्ति। अतः चतुर्भुजांश प्रभवः वंशः। सः वंशः सूर्यकुलः, सूर्यकुलं, सूर्यवंशः। प्रथमसर्गे सः उक्तवान्, क्व सूर्यप्रभवो वंशः। सूर्यप्रभवः वंशः। वंशस्य कारणभूतः सूर्यः, प्रभवः नाम कारणभूतः, नाम तस्मादेव उद्भवति इत्यर्थः। सूर्यप्रभवः वंशः। अत्र रामः इति चतुर्भुज अंश प्रभवः वंशः। अतः रामात् सः स्वीकरोति, रामवंशः। तत्र तेषां रामादयः सन्ति, तेषाम् अपत्यानि सन्ति, पुत्रादयः सन्ति। ते कीदृशाः सन्ति? दानप्रवृत्तेः अनुपारतानाम्। दान इति चेत् जानीमः, दानं त्यागः इत्यर्थः। त्यागकरणे रतानां, निरन्तरं तत्कार्यं, दानकार्यं ते कुर्वन्ति। तत्र प्रवृत्तिः अस्त्येव। सर्वथा ते त्यागशालिनः सन्ति,
दानं कुर्वन्ति एव। दानप्रवृत्तेः अनुपारतानां निरन्तरं तत् कार्यं कुर्वन्ति। एवं समृद्धिम् आप्नोति स्म। विप्रससार अष्टधा भिन्नः वंशः चतुर्भुजांश प्रभवः वंशः अष्टधा भिन्नः विप्रससार नाम अष्टपरम्परा कुलं रामस्य लक्ष्मणस्य रामस्य पुत्रः लक्ष्मणस्य पुत्रः भरतस्य शत्रुघ्नस्य एवं तेषां पुत्राः तेषां संख्या तु 8 अतः तेषाम् अष्टधा भिन्नः वंशः तेषां वंशः तेषां पुत्रादयः सन्ति। एवं वंशस्य वृद्धिः अस्ति। अस्मिन् सन्दर्भे कालिदासः शास्त्रात् एकं विषयं स्वीकृत्य उदाहरणं प्रदर्शयति। दिग्गजाः सन्ति कति 8 दिग्गजाः सन्ति। तेषां उत्पत्तिः प्रभावः कुतः जातः दिग्गजानां योनिः अथवा उत्पत्तिस्थानं कारणं किम् इति विचारण संदर्भे सः एकस्य पदस्य उपयोगं करोति सामयोनिः इति। सुरद्वीपानां सामयो इव सामयोनिः सुरद्वीपानां इव सामयोनिः सामयोनिः तस्य विवरणं वदामि। अत्र सुरद्वीपः नाम गजः इत्यर्थः। देवलोके यः गजः अस्ति सुरद्वीपः देवलोकगजः तस्य ततः वंशः गजस्य वंशः वृद्धिम् आप्नोति। कथम् 8 रूपेण 8 भिन्नः वंशः सुरद्वीपानां वंशः 8 भिन्नः नाम 8 दिग्गजाः जाताः वंशः वृद्धिं प्राप्नोति। अस्मिन् सन्दर्भे मूलं कुलस्य मूलं यदस्ति अथवा उत्पत्तिस्थानमस्ति उत्पत्तेः कारणभूतं यदस्ति तत् सूचयति कालिदासः सामयोनिः इति। वयं जानीमः 4 वेदाः सन्ति तत्र ऋग्वेदः यजुर्वेदः सामवेदः अथर्वणवेदः इति अत्यंत परिचितः विषयः एव। अत्र साम इति वेदस्य विषये उल्लेखनं करोति। सामगानेन 8 दिग्गजानां वृद्धिः अभवत् इति। सुरद्वीपानां वंशवृद्धिः देवगजस्य अथवा 8 दिग्गजानां
वृद्धिः कथम् इति चेत् सामगानेन साम तादृशम् अत्र दिग्गजानाम् उत्पत्तेः कारणभूतं यदस्ति सुरगजानां कारणभूतम् अस्ति साम, अतः सामयोनिः इति। इदानीम् अगस्त्यस्य एकं नाम अस्ति कुम्भसम्भवः इति वदामः। अतः यस्मात् उद्भवति तस्य नाम योनिः इति वदामः। अतः सामयोनिः नाम साम कारणेन अथवा सामवेदात् आगतः उत्पन्नः, सामवेदात् उत्पन्नाः सुरगजाः, अतः सामयोनिः। सुरगजस्य नाम सामयोनिः, नाम अष्टदिग्गजानां का नाम अस्ति सामयोनिः। यथा अगस्त्यस्य नाम अस्ति कुम्भयोनिः इति, एवम् अस्ति सामयोनिः इति दिग्गजानाम्। अस्मिन् सन्दर्भे व्याख्यानकर्ता मल्लीनाथः एतस्य अर्थस्य प्रतिपादनार्थं सामयोनिः इति पदस्य व्याख्यानं करोति। तत्र सः कथयति, पालकाप्यः इति एकः मुनिः, सः एतस्मिन् विषये उक्तवान् अस्ति इति। पूर्वं ब्रह्मदेवः दिग्गजानां सृष्टिनिमित्तं सूर्यस्य अंडकपालद्वयं स्वीकृत्य तस्य स्पर्शनं कुर्वन् सामानि सप्त सामानि गायति स्म। तदा अष्ट गजाः उत्पन्नाः। सूर्यस्य अंडकपाले द्वे समानीय प्रजापतिः हस्ताभ्यां परिगृह्याथ सप्त सामानि अगायत। गायतः ब्रह्मणस्तस्मात् समुत्पेतुः मदङ्गजाः। यदा ब्रह्मदेवः सामानि गायति तस्मिन् सन्दर्भे मतङ्गजाः दिग्गजाः उत्पन्नाः, तेषां सृष्टिः अभवत् इति। अतः शास्त्रे यदुक्तम् अस्ति तं विषयम् आश्रित्य उचित सन्दर्भे कालिदासः प्रयोगं करोति। सामान्यं नैषधं विद्वदौषधम् इति वदामः। नैषधमहाकाव्ये शास्त्राणाम् आधारेण वर्णयति श्रीहर्षः इति। अतः बहुत्र शास्त्राणां प्रयोगः अथवा विचाराः भवन्ति। अतः सम्यक् ये शास्त्राणि जानन्ति ते एव अवगच्छन्ति नैषधकाव्यं, तस्य काव्यस्य तात्पर्यम्। किन्तु कालिदासस्य शैली तु कठिना न। वैदर्भी इति वदामः, द्राक्षापाकः इति वदामः। यथा द्राक्षाफलस्य रस आस्वादनार्थं कष्टम् अस्माभिः न अनुभोक्तव्यं। सरलतया फलं स्वीकृत्य मुखे स्थापयामः, पर्याप्तं।
रसास्वादः भवत्येव। एवं सरलरीत्या काव्यरसास्वादनार्थं शास्त्रस्यापि परिचयं करोति। अतः शास्त्रे विद्यमानान् अंशान् काव्ये यदा प्रयोगं करोति तत्रापि सारल्यम् आनयति कालिदासः। तदेव कालिदासस्य वैशिष्ट्यमस्ति। एवं पूर्वस्मिन् श्लोके धातुः उपसर्गसहितं यदा आगच्छति यद्यपि भिन्नः अर्थः भवति किन्तु भिन्नार्थं प्रकटयितुं सामर्थ्यं धातोः एव अस्ति इति प्रतिपादितवान्। अत्र दिग्गजानां सृष्टिविषये शास्त्रे यदुक्तमस्ति तद् आश्रित्य केवलम् एकेन पदेन शास्त्रविचारम् उक्तवान् सामयोनिः इति। गीतायामपि भगवान् उक्तवानस्ति वेदानां सामवेदोऽस्मि इति। अतः सामवेदस्य मुख्यत्वमस्ति एव। नाम अन्य वेदानां मुख्यत्वं नास्ति इत्यर्थः न। सः अक्षराणाम् अकारोऽस्मि इति उक्तवान्, अतः अकारस्य एव प्राधान्यम् इति न। अन्येषां सर्वेषाम् अक्षराणामपि प्राधान्यमस्ति। एवमेव वेदानां सामवेदोऽस्मि यदा भगवता उक्तं तदा केवलं सामवेदस्य एव प्राधान्यमिति न, अन्येषां सर्वेषां वेदानामपि प्राधान्यमस्ति एव। किन्तु तस्य प्रीतिः अस्ति इति तस्मिन् सन्दर्भे सः उद्घोषितवान् भगवान्। एवं सामवेदस्य उल्लेखः करणीयः इति उचितं सन्दर्भं प्रतीक्षमाणः आसीत् कालिदासः। अत्र वंशवृद्धिसन्दर्भे पश्यतु कथं पासिटिव् थिङ्किङ्ग् इति वदामः किल, भावात्मकचिन्तनं, तादृशं भावात्मकरूपेण सः उचितसन्दर्भे सामवेदस्य उल्लेखनं कृतवान् अस्ति। रामादीनां पुत्रादयः तेषां वंशवृद्धिः एवं वर्णनसन्दर्भे दिग्गजानाम् उदाहरणं तेषां मूलपुरुषः अस्ति, मूलम् अस्ति सामवेदः। अतः सामवेदात् उत्पन्नाः इति शास्त्रविचारं मनसि निधाय वर्णितवान् अस्ति कालिदासः। एवं स्वकाव्ये शास्त्र अनुगुणं वर्णयति। अलङ्कारेषु शब्दप्रयोगेषु पदानां प्रयोगं करोति कालिदासः। तेन कारणेन एव तस्य कवेः अत्यन्तप्रसिद्धिः, कविकुलगुरुः, कविसार्वभौमः इत्यादि प्रशंसा तेन प्राप्ता। अतः तादृशस्य महाकवेः काव्यस्य किञ्चित् मात्रेण, सम्पूर्णं काव्यं वयं पठामः इति न, किञ्चित् मात्रेण वयं पठामः, तत्रापि अस्माकं रसास्वादः अस्ति एव, शास्त्रपरिचयः अपि अस्ति। तदर्थम् ईश्वर इच्छा एव। ईश्वरेच्छया वयम् एतादृशं पठितुं महाकवेः, प्रसिद्धस्य महाकवेः काव्यस्य परिचयं प्राप्तुम् ईश्वरः संकल्पं कृतवान् अस्ति, अनुग्रहं कृतवान् अस्ति। तस्य इच्छया एव वयम् इदानीं संस्कृतमपि पठामः, संस्कृतकार्यमपि कुर्मः, अग्रे तस्य अनुवर्तनं कुर्मः। अवशिष्टम् अग्रिमवर्गे पश्यामः। वदतु संस्कृतं, जयतु भारतम्। नमस्कारः।